दकारान्तः नपुंसकलिङ्गः एतद् शब्दः। दकारान्तः नपुंसकलिङ्गः एतद् शब्दः। एतत् एतत् एते एते एतानि एतानि एतत् एतत् एते एते एतानि एतानि एतेन एतेन एताभ्याम् एताभ्याम् एतैः एतैः एतस्मै एतस्मै एताभ्याम् एताभ्याम् एतेभ्यः एतेभ्यः एतस्मात् एतस्मात् एताभ्याम् एताभ्याम् एतेभ्यः एतेभ्यः एतस्य एतस्य एतयोः एतयोः एतेषाम् एतेषाम् एतस्मिन् एतस्मिन् एतयोः एतयोः एतेषु एतेषु एतत् एते एतानि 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 एतेन एताभ्याम् एतैः एतेन एताभ्याम् एतैः एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मै एताभ्याम् एतेभ्यः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्य एतयोः एतेषाम् एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु एतस्मिन् एतयोः एतेषु एतस्मिन् एतयोः एतेषु एतत् एते एतानि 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 एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु एतस्मिन् एतयोः एतेषु एतस्मिन् एतयोः एतेषु एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम् एतैः एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम् एतैः एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु एतस्मिन् एतयोः एतेषु एतस्मिन् एतयोः एतेषु
दकारान्तः नपुंसकलिङ्गः एतत् शब्दः एतत् एते एतानि एतत् एते एतानि एतेन एताभ्याम् एतैः एतस्मै एताभ्याम् एतेभ्यः एतस्मात् एताभ्याम् एतेभ्यः एतस्य एतयोः एतेषाम् एतस्मिन् एतयोः एतेषु